उत्पन्नं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां प्रियमैश्वर्यं चन्द्रसूर्याग्निवर्णाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायो धनं सूर्यो धनमसो धनमिन्द्रो बृहस्पतिवर्णं धनमस्तुते वैरतेय सोममृदः सोमं धनस्तु सोमिनो मह्यं ददातु सोमिने न क्रोधनोदमात्सर्यनलोभो विषुभावतिः भवन्तु पुण्यानां भक्तानां श्रीसूक्तं जभेंसिदा पद्मप्रिय वर्षन्तु मे विभावरेति वो विप्रस्य विद्यता रोहन्तु सर्वबीजादृशो ब्रह्मद्विषोतिः पद्मप्रिये पद्मने पद्मदलाजिताक्षे विश्वप्रिये विश्वमनोनुकूले तत्पादपद्मं मयि सन्निधत्ता जाता पद्मातुद्राजिताक्षे गम्भीरा शुभ्रवस्तोत्तरीया लक्ष्मीर्विदेते स्थापिते हेमकुन्दे नित्यं सा पद्महस्ता मम सर्वमाङ्गल्ययुक्ता लक्ष्मी क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरी दासे भूतमत्तदेव वनितां लोकैकदीपाङ्कुरां श्रीमन्मदकटाक्षलब्धिवत् ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी श्रीलक्ष्मीश्चावसन्न भव सर्वदः पराङ्कुशोपात भवेति मुद्रां करवैरहंसीं कमलातनस्तां बालार्कवृवान्द्रनेत्रं भजेहमम्बां जगदीश्वरीं धां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्ते तक्तविदे तपो नामत्रधीतामरसावाचमकृता अत्र आतका सख्यानिधानिते वद्वेषां लक्ष्मीर्षा च वाचे प्रणो देवी सरस्वती वादे वीरभाजनीमते श्रीराममित्रियवतु सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाथ भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमः बलविकर्णाय नमः बलाय नमः बलप्रमदनाय नमः सर्वभूतदमनाय नमः मनोन्मनाय नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतर ब्रह्मणोऽधिपतर ब्रह्मा शिवो मे अस्तु सदा शिवों नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्रिकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय ते नमो नमः नमः सोमाय च रुद्राय च नमः साम्राजरुणाय च नमः शङ्खाय च पशुपतये च नमो उग्राय च भीमाय च ग्रेवधाकृते द्रवो वृक्षेभ्यो नमस्काराय च नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अरणि हर हर पार्वतीपते हर हर महादेव शंभो शंकरानंदी नंदी महाकाली महालक्ष्मी महासरस्वती स्वरूप चंडीवरदेवी नमः रत्नाभिषेको वस्तु कनकाभिषेको वस्तु पूर्णाभिषेको वस्तु हेलो विग्रह వేరే బేషన్ ఉండే బేషన్ తీసుకుని ఇంకో బేషన్ పెద్ద బేషన్ ఉండే కొట్టు ఫోటో కొట్టు నాని వీడియో తీసి ఐఫోన్ ముట్టుకో ఓ అన్నా వీడియో తీస్తా నువ్వు చూడలే స్వామి ఇది కావాలంటే శనివారం వీడియో ఎట్లయితే దగ్గర పెట్టుకున్నాను రేపు ఎల్లుండి శనివారం ఎక్కువ ఉన్నాయి అమ్మవారిని చేసినా